गौरीपुत्रं विनायकं भक्तवासं स्मरे नित्यम् आयुष्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्धकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यय्य पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं पदं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टादशो ब्राह्मणान् च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादात् इदొక మూడు శ్లోకాలు గణేశ బడే ఉన్నాయి ఐదు ఉండాలి मुदाकराख्यमोदकं सदा विमुक्तिसाधकं कलाधरावतं सतं विलासलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं सदा शुभाशुनायकं नमामि तं विनायकम् न ते तडाति भीकरं नवोदितात्कभास्करं नमस्सुरारिनिर्घरं नटादितापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये फलात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यसुन्दरं दरेतरो